हरिः ॐ शन्नो देवीरविष्टय आपो भवन्तु वेदये संजोरविश्रवन्तु नः। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्दण्डसम्भूतं तन्नमामि शनेश्वरम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले चन्दनं समर्पयामि। त्वां गन्धर्वा अखनौ स्वामिन्द्र स्वां बृहस्पतिः तवामोखधे सोमो राजा विद्वान् लक्ष्मादमुच्यत। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षदानं समर्पयामि। अक्षन्नमे मदन्तजवप्रिया अदुःखद हस्तोखत स्वभानवो विप्राणविष्ठया मतिजो जान्मिन्द्रते हरे। सौभाग्यद्रव्यं समर्पयामि। अहिरिव भोगैः पर्जेति वाहञ्जाय हेतिं परिबाधमानः। हस्तगुणो विषवाभ्योनान् भूमाम्बुमागुसं परिपादविषपदः। सौभाग्यद्रव्यं समर्पयामि। ऋतुकालोद्भव पुष्पं समर्पयामि। ओषधीः प्रतिमोदध्वं भगवतीः प्रसुवरीः शिवा इव सजित्वरीर्विरुधः पारष्णवः। ऋतुकालोद्भव पत्रपुष्पं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले महानैवेद्यं निवेदयामि।